पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं प्रथमं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वोऽजायते सर्वं जगदिदं तत्त्वस्तिष्ठते सर्वं जगदिदं त्रैलयमेष्यति सर्वं जगदिदं त्रयप्रत्येति त्वं भूमिरापो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सु वरो गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितम् तारेण रुद्धम् एतत्तममनुस्वरूपम् ऋकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चाद्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निधृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् वदं च वरदं हस्तैर्बिभ्राणं मोषगध्वजम् रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससम् रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभूषितम् भक्तानुकम्पितं देवं जगत्कारणमच्युतम् आविर्भूतं च दृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवं ध्यायते यो नित्यं स योगी योगिनां परः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशिने शुभसुताय श्रीवरदमूर्तये नमो नमः प्रजनने ब्रह्मातिष्ठतो आलयोर्विष्णुस्तिष्ठतो
तिष्ठतो कण्ठे वसवस्तिष्ठन्तो वक्त्रे सरस्वती तिष्ठतो नासिकयोर्वायुस्तिष्ठतो नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्णयोश्यो तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तो मूर्धादित्यास्तिष्ठन्तो शिरसिमहादेवस्तिष्ठतो शिखायां वामदेवस्तिष्ठतो शिष्टे विनायके तिष्ठतो पुरतश्शूले तिष्ठतो आश्रयो शिवाशङ्करो तिष्ठेताम् सर्वतो वायुस्तिष्ठतो ततो वै सर्वतो विद्युत्कालामालापरिवृतस्तिष्ठतो सर्वे शृङ्गे च सर्वा देवता यथास्थानं तिष्ठन्तो मागुं रक्षन्तो अस्मान् सर्वान् रक्षन्तो अग्निरेवाशिषः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे स्थितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि स्थिताः वेदो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिता शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसि श्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले स्थितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि स्थितः मूर्ध्ना हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यो स्थितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्मात्मा पुनराविर्भागात् पुनः प्राणः पुनरागोतमागात् वैश्वानरो रश्मिधर्मावधानः अन्तस्तिष्ठत्वमृतस्य गोपाः आराधितो मनुष्यैस्त्वं सिद्धेर्देवासुराभिः आराधयामि भक्त्या त्वामां गृहाण महेश्वरा आत्मावहं त्वहरजस्तके सतज्वेतिरज्वे सह केतुमतिः पादाजगैर्फलमधिर्मनोजवैराय शीघ्रं मम हव्याय सर्वो ईशानमावाहयामि स्वामिन् सर्वजगन्नाथयावत्पूजावसानकम् तावत्त्वं प्रेयभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप्छन्दः अघोरऋषिः अमृतानुष्टुप्छन्दः श्रीशङ्करशरणमूर्तिस्वरूपो योधावादित्यः स एष परमपुरुषस्य मृत्युञ्जय त्र्यम्बकरुद्रो देवता
लक्ष्मीकृतजलमाय विष्टगाय सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रो विष्णुभः तिस्रः पङ्क्तयः सप्ताविष्णुभोर्द्वे जगत्यो परमेष्ठे ऋषिः जगते छन्दः अस्माकं सर्वेषां समस्तवापक्षयार्थे न्यासे विनियोगः ॐ अग्निहोत्रात्मने कृष्णाभ्यां नमः ॐ दर्शपूर्णमादात्मने तर्जनीभ्यां नमः ॐ चातुर्मास्यात्मने मध्यमाभ्यां नमः ॐ विरूढपशुबन्धात्मने अनामिकाभ्यां नमः ॐ ज्योतिष्ठोमात्मने गणेशिकाभ्यां नमः ॐ सर्वनिरतात्मने गणपतिकरपृष्ठाभ्यां नमः ॐ अग्निहोत्रात्मने हृदयाय नमः ॐ दर्शवर्णादात्मने जलये स्वाहा ॐ चातुर्मास्यात्मने ध्याये विषये ॐ निरोधपशुबन्धात्मने गणपतये ॐ ज्योतिष्ठोमात्मने नेत्रप्रियाय विषये ॐ सर्वनिरतात्मने अस्त्राय विषये भूतभवस्वरोमिति दिग्बन्धः ध्यानम् आपातालनभद्रान्तभवनप्रभाण्डमावित्पुरज्योतिष्पाटिकलिङ्गमौलिविलसत्पुरेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीडमनिडं रुद्रानवाकाञ्चबन्धाय दीप्तिसहितये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डं व्याप्तदेहः कण्ठे कालार्कवत्ताकलशशिकलाश्चण्डगोदण्डहस्ताः रक्षारुद्राक्षभूषा प्रणतवयहराश्याम्भवामूर्तिवेदा रुद्राश्रीरुद्रसूत्रप्रकटितभवानप्रयच्छन्दसौख्यम् कैलासशिखरे रम्ये रङ्गरस्य शिवालये शिवसङ्कल्पमस्तु शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् सुशुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे गन्धाश्च मे भर्ताश्च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे शीलञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे लक्ष्मञ्च मे नामयश्च मे धीराश्च मे दीर्घायुक्तञ्च मे नमित्रञ्च मे भयञ्च मे सुरञ्च मे जयनञ्च मे सोषा च मे सुदिनञ्च मे इडादेवहोर्मनुर्यज्ञनिर्बृहस्पतिरुत्थामदानि शगुंसिषद्विश्वे देवास्सोक्तवाचः पृथिवीमा धर्मामाहितुं श्रेर्मधुमनिष्ठे मधुजनिष्ठे मधुवक्ष्यामि मधुवदिष्यामि मधुमदे देवेभ्यो वाचमुद्यासगं शुश्रूषेण्यामनुष्येभ्यस्तं मा देवा अवन्तशोभायै पितरो नुमदन्तु नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः
मङ्गलः ये चेमागुं रुद्रा हरितो दिक्षुशिला सहस्रशो वैशाम्भेरयैमहे असौर्योपसर्पतिनीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नलजन्नदहार्यः उदैनं विश्वाभूतानिलदृष्टोदयजातिः नमो अस्तमीलग्रीवाय सहस्राक्षाय गमिषे अथो ये अस्य सत्त्वानोऽहङ्गेभ्यो नमः प्रपञ्चधन्वनस्त्वभयोराग्नियोज्याम् याश्चरे हस्तैषमपराधा भगवोपा अवदत्यधनस्त्वं सहस्राक्षते सुधे निषेव्य कल्याणाम् मुखाशिवो न सुमना भव विद्यन्धनत्वभर्तिनो विषयो मानवाङ्कृता अनेषन्नस्येषव आभरस्य निषङ्गतिः याते हेतुर्मेषुष्टमहस्ते भोवते धमो तयास्मान् विश्वतस्मयक्ष्मया परिभुजा नमस्ते अस्तायुधाय नारदाय च शतवे उभाभ्यामुदते नमो बाहुभ्यान्तवधन्वने वरिते धन्वनोहेतिरसामृणकविश्वतः अथो यदि सुषस्तवारे अस्मन्निधेहितम् श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय श्रीमते पथीनां पतये नमो नमो बभ्रशाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपीतिले पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः सुगात्मयाहनिजाय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय गक्षाणां पतये नमो नमो भुवन्तये वारिवस्मृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पद्मीनां पतये नमो नमः कृत्स्नभीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघागुंसभ्यो मुष्णतां पतये नमो नमोऽसि मध्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमध्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो धृतभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च
वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्भ्यो धन्वकभ्यश्च वो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमो भवाय च रुद्राय च नमः शर्वाय च पतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढुष्टमाय सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे च नमः शीघ्रियाय च शीघ्राय च नम ऊर्व्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च रोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चाहनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णेषवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नम आकार्याय च लाद्याय च नमः षष्ट्याय च फेन्याय च नमः श्रीकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः किगोशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदय्याय च निवेश्याय च
नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णशद्याय च नमोपगुरमाणाय चाभिघ्नते च नम आक्षिदते च प्रक्षिदते च नमो वक्किलिकेभ्यो देवानागो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेर्मा रोमो येषाम् किञ्चनाममत् या ते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागो रुद्राय तमसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृते क्षयद्वीराय नमसा विधेमते यच्छमनुरायजे पिता तदस्याम तव रुद्रप्रणीतो मानो महान्तमुतमानो अर्भकम् मानौक्षन्तमुतमानमुक्षितम् मानो वधेः पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रोह्यधा च नः शर्म यच्छद्विबर्हा स्तुहि श्रुतम् कर्तसदंयुवानम् मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतर्वृणक्तपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेढ्वस्तोकाय मनयाय मृडया मेढुष्टमशिवतमशिवो नः सुमना भव रमे वृक्ष आयुधम् निधाय कृत्तिम् वसान आचर पिनाकम् विप्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुंहेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या तेषागुं सहस्रयोजने अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलभृदायव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयामुंसश्च दिशो रुद्रावितस्थिरे तेषामु सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे
क्षेये दिवि येषामन्नं वातो वर्षमिषमस्तेभ्यो दश प्राचीर्दश दक्षिणा दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्णो द्वेष्टितं वोजम्भे दधामि त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु यो ओषधीषु यो रुद्रो विश्वा तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषु सुधन्वा यो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशो मनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिवर्षणः एते सहस्रमयुतं वाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व सदाशिवो ॐ अग्ना विष्णो सदोषसे मा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च ओजश्च मे सहश्च आयुश्च मे आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे ज्येष्ठ्यञ्च आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जयमा च मे परिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वशश्च मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे सुपथञ्च मरुद्धञ्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे सोषा च मे सुदिनञ्च मे ऊर्क्ष मे सोन्द्रता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्धिश्च मे सपेतिश्च मे कृषिश्च मे वृष्टिश्च मे जयित्रञ्च औद्भिद्यञ्च मे रजिश्च मे रायश्च मे पुष्टञ्च मे वृष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे गोयवाश्च मेऽन्नञ्च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे हल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गव
नवष्टमे नवष्टमे श्यामाकाष्टमे नीवाराष्टमे अस्माचमे मृत्तिकाचमे गिरजष्टमे पर्वताष्टमे सिकताष्टमे वनस्पतयष्टमे हिरण्यञ्चमे जष्टमे सीसञ्चमे त्रपष्टमे श्यामञ्चमे लोहञ्चमे अग्निष्टम वीरुधष्टम ओषधयष्टमे कृष्णपच्यञ्चमे कृष्णपच्यञ्चमे ग्राम्याष्टमे वसव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तञ्चमे वित्तिष्टमे भूतञ्चमे भूतिष्टमे वसुतमे वसतिष्टमे कर्म च मे शक्तिष्टमे अर्थश्चम इतिष्टमे गतिष्टमे अग्निष्टम इन्द्रष्टमे सोमष्टम इन्द्रष्टमे सविता चम इन्द्रष्टमे पूषाचम इन्द्रष्टमे बृहस्पतिष्टम इन्द्रष्टमे मित्रष्टम वरुणष्टम इन्द्रष्टमे त्वष्टाचम इन्द्रष्टमे धाताचम इन्द्रष्टमे विष्णुष्टम इन्द्रष्टमे श्विनौ चम इन्द्रष्टमे मरुतश्चम इन्द्रष्टमे विश्वे च मे देवा इन्द्रष्टमे पृथिवी चम इन्द्रष्टमेऽन्तरिक्षं चम इन्द्रष्टमे द्यौश्चम इन्द्रष्टमे दिशश्चम इन्द्रष्टमे मूर्धा चम इन्द्रष्टमे प्रजापतिश्चम इन्द्रष्टमे अगोंसुष्टमे रश्मिष्टमे दाभ्यष्टमे दिपतिष्टमौपागोंसुष्टमे तर्यामष्टम ऐन्द्रवायवष्टमे मैत्रावरुणष्टम आश्विनष्टमे प्रतिप्रस्थानष्टमे शुक्रष्टमे मन्थी चम आग्रहिणष्टमे वैश्वदेवष्टमे ध्रुवष्टमे वैश्वानरष्टम ऋतुग्रहाष्टमे दिग्राह्याष्टम ऐन्द्राग्नष्टमे वैश्वदेवष्टमे मरुत्वतीयाष्टमे माहेन्द्रष्टम आदित्यष्टमे सावित्रष्टमे सारस्वतष्टमे पौष्णष्टमे पात्नीवतष्टमे हार्योजनष्टमे इद्धमष्टमे बर्हिष्टमे वेदिष्टमे धिष्णियाष्टमे श्रुतष्टमे चमसाष्टमे ग्रावाणष्टमे स्वरवष्टम उपरवाष्टमे धिषवणे च मे द्रोणकलशष्टमे वायव्यानि च मे पूतभृच्चम आधवनीयष्टम आग्नेध्रं च मे हविर्धानं च मे गृहाष्टमे सदष्टमे पुरोडाशाष्टमे पचताष्टमे वपृथष्टमे स्वगाकारष्टमे अग्निष्टमे घर्मष्टमेऽर्कष्टमे सूर्यष्टमे प्राणष्टमे श्वमेधष्टमे पृथिवी च मे दितिष्टमे दितिष्टमे द्यौष्टमे षट्वरीरङ्गुलयोनिषष्टमे यज्ञेन कल्पन्तामृक्षमे साम च मे स्तोमष्टमे यजुष्टमे दीक्षा च मे तपश्चम ऋतुष्टमे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् गर्भाष्टमे वत्साष्टमे त्रिविष्टमे त्रिवीचमे दित्यवाष्टमे दित्यौही च मे पञ्चाविष्टमे पञ्चावीचमे त्रिवत्सष्टमे त्रिवत्सा च मे तुर्यवाष्टमे तुर्यौही च मे पष्ठवाष्टमे पष्ठौही च उक्षा च मे वशा च मर्षभष्टमे वेहच्चमे धेनुश्चम आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पता श्रोत्रियज्ञेन कल्पता मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च
विश्वानिगोषश्च मे वाजश्च प्रसवश्चाभिजश्च क्रतुश्च व्यष्टियश्चान्त्यायनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनीर्बृहस्पतिरुक्था मदानिशगोऽसिषद्विश्वे देवाः सूक्तवाचः पृथिवीमातर्मामाहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि देवेभ्यो वाचमुद्यासुगुंशुश्रोषेण्याम् मनुष्येभ्यस्तम् मा देवा अवन्तु शोभायै पितरोऽनुमोदन्तु अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा ॐ चातुर्मास्यात्मने शिखायै वषट् ॐ निरूढपशुबन्धात्मने कवचाय हुम् ॐ ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट् ॐ सर्वकृत्वात्मने अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्विमोकः शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकम् शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय शयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम् पृतनाजितगो सहमानमुग्रमग्निगो हुवेम परमात् सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्चो दानव्यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीन् लोकह्यमादयन्ता कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ समिद्युवसे वृषन्नग्ने विश्वान्यर्य इडस्पदे समिध्यसे स नो वसून्याभरा सङ्गच्छध्वं संवदध्वं संभोमनांसि जानता देवाभागं यथा पूर्वे सञ्जानाना उपासते समानो मन्त्रः समितिः समाने समानं मनः सह चित्तमेषाम् समानं मन्त्रमभिमन्त्रयेव समानेन वो हविषा जोमि समानी वागोतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासति ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नमो ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 आभिर्गेर्भिर्यद
ततो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रा रुजासि भूयिष्ठभाजो अदते स्याम ब्रह्म प्रावादिष्मतन्नो माहासीत् ॐ शान्तिः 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 चालू कर सकते नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय
गंगाधराय नमो मृत्युंजयाय नमो सर्वेश्वराय नमो परमेश्वराय